इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी श्वः एडवांटेज हेल्थकेयर इंडिया एएचसीआई इत्यस्य षष्ठं संस्करणं आभासीय माध्यमेन उद्घाटयिष्यति। प्रधानमन्त्री केरलप्रदेशाय वन्दे भारत एक्सप्रेस इति यानस्य हरितपतालोकोत्तोलनेन समं नैकासां विकास परियोजनानां उद्घाटनं विहितवान्। विदेशमन्त्री डॉ एस जयशंकरः अद्य पाकिस्तानम् अभिलक्ष्य उक्तवान् यत् आतंक समर्थक प्रतिवेशिभिः सह सामान्य व्यवहारः दुष्करः। विदेशमन्त्रालयेन उक्तं यत् सूडानदेशे प्रभावित भारतीयानां प्रथमः समूहः कावेरी अभियानान्तर्गतं निर्गतः, अपि च इण्डियन प्रीमियर लीग 20-20 स्पर्धायाम् अद्य सायंकाले 7:30 अहमदाबादस्य नरेन्द्रमोदी क्रीडांगणे गुजरात टाइटन्स दलं मुम्बई इण्डियन्स दलेन समं क्रीडिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी श्वः एडवांटेज हेल्थकेयर इण्डिया एएचसीआई इत्यस्य षष्ठं संस्करणं आभासीय माध्यमेन उद्घाटयिष्यति। स्वास्थ्यमन्त्रालयेन अयं द्विदिवसीयः कार्यक्रमः नवदिल्लीस्थ प्रगतिमैदान इति स्थले आयोज्यते। अस्मिन् कार्यक्रमे स्वास्थ्यमन्त्री डॉ मनसुख मंडाविया, सिक्किमराज्यस्य मुख्यमन्त्री प्रेमसिंह तामांगः, त्रिपुराराज्यस्य मुख्यमन्त्री डॉ मानिक साह, वरिष्ठनेतारः, राष्ट्रियराज्यीय उच्चस्तरीय नेतारश्च सहभागितां करिष्यन्ति। अस्मिन् कार्यक्रमे दशदेशानां स्वास्थ्यमन्त्रिणः अपि उपस्थिताः भविष्यन्ति। अद्य नवदिल्ल्यां स्वास्थ्य परिवार कल्याण मन्त्रालयस्य अतिरिक्त सचिवः लव अग्रवालः पत्रकारान् सम्बोधितवान् यत् पारिस्थितिकी तन्त्रस्य निर्माणे स्वास्थ्यसेवोद्योगस्य विभिन्न हितधारकाणां मध्ये वैश्विक सहभागितां निर्मातुं बलं प्रदास्यते। सः अवदत् यत् प्राथमिकता तु रोगिणां स्वास्थ्यसेवायाः कार्यबलस्य गतिशीलता विषये भविष्यति, येन रोगिभ्यः मूल्याधारित स्वास्थ्यसेवाः समस्यां विनैव प्रदातुं शक्यन्ते। प्रधानमन्त्री नरेन्द्रमोदी केरलप्रदेशाय वन्दे भारत एक्सप्रेस इति यानस्य हरितपताका उत्तोलनेन समं नैकासां विकास परियोजनानां उद्घाटनं विहितवान्। प्रधानमन्त्री अद्य तिरुवनन्तपुरे तिरुवनन्तपुरम कासरगोडयोः मध्ये केरलस्य प्रथमस्य वन्दे भारत एक्सप्रेस इति रेलयानस्य शुभारम्भं कृतवान्। इदं रेलयानं केरलस्य 11 जनपदान् सेवया व्याप्तान् करिष्यति। अनेन यानेन तिरुवनन्तपुरम कासरगोड नगरयोः प्रायः 88.5 किलोमीटर मितस्य यात्रां 8 घण्टाभिः पूर्णां कर्तुं शक्यते। कोल्लम, कोट्टायम, एर्नाकुलम टाउन, त्रिशूर, शोरानूर, कोझिकोड, कन्नूर इत्यादीनि अस्य विरामस्थानानि भविष्यन्ति। अस्मिन्नवसरे प्रधानमन्त्रिणा 200-300 कोटिरूप्यात्मिक्यः विभिन्नाः परियोजनाः राष्ट्राय समर्पिताः। प्रधानमन्त्री कोच्चि जलमेट्रोयानम् अपि राष्ट्राय समर्पितवान्। प्रधानमन्त्रिणा तिरुवनन्तपुरम नगरे डिजिटल विज्ञान उद्यानस्य शिलान्यासः अपि कृतः। अस्य उद्यानस्य परिकल्पना शिक्षाशास्त्रेण समं उद्योगैः व्यावसायिक घटकैश्च आभासीय उत्पादानां सेवानां च विकासाय मुख्यशोधकेन्द्रत्वेन कृता अस्ति। तिरुवनन्तपुरे सभां सम्बोधयन् श्रीमोदी उक्तवान् यत् भारतस्य प्रगतेः समृद्धेश्च कृते सर्वकारः सहकारी संघवादं प्रोत्साहयति। तेनोक्तं भारतस्य विकासाय राज्यानां विकासं सर्वकारः एकं सोपानरूपेण पश्यति। सः अवदत् यत् यदा केरलस्य विकासः भविष्यति तदा भारतस्य अपि वृद्धिः द्रुततरगत्या भविष्यति। श्रीमोदिना उक्तं यत् विगत नववर्षेष् सम्पर्कमार्गाणाम् आधारभूत संरचनायाः कृते सर्वकारेण अद्भुतवेगेन कार्यं कृतमस्ति। केन्द्रसर्वकारेण आधारभूत संरचनानां विकासाय 10 लक्षकोटितोप्यधिकरूप्यकाणां व्ययः प्रस्तावितः अस्ति। प्रधानमन्त्रिणा उक्तं यत् देशः अपूर्ववेगेन परिमाणेन च प्रगतिं करोति। वैश्विक संकटकाले सम्पूर्णं विश्वं भारतं वृद्धेः साक्षात् स्थानत्वेन पश्यति। आधुनिक सुविधाभिः सुसज्जितानि वन्दे भारत रेलयानानि पर्यावरणस्य हानिं न कृत्वा उच्चवेगेन यात्रायाः अनुभवं कारयिष्यन्ति।
प्रधानमन्त्री नरेन्द्रमोदी केन्द्रशासित प्रदेशे दादरा नगर हवेली इत्यत्र तथा च दमनदिवसे सिलवासा इत्यत्र अष्टशताधिक चतुस्सहस्र कोटि रूप्यकाणां विविध परियोजनानां उद्घाटनम् आधारशिलास्थापनं च करिष्यति। प्रधानमन्त्री सिलवासा नगरस्य नमो चिकित्सा शिक्षा अनुसन्धान संस्थानं राष्ट्राय समर्पयिष्यति। सः सिलवासा नगर समीपं सायली ग्रामे एकां सभाम् अपि सम्बोधयिष्यति। विदेशमन्त्रालयेन उक्तं यत् सुडानदेशे प्रभावित भारतीयानां प्रथमः समूहः कावेरी अभियानान्तर्गतं निर्गतः। मन्त्रालयस्य प्रवक्ता अरिन्दम बागची इत्यनेन ट्वीट माध्यमेन उक्तं यत् विमाने अष्टसप्तत्युत्तर द्विशत जनैः सह आईएनएस सुमेधा जलपोतः सुडानतः जिद्दाहं प्रति प्रस्थितवान्। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे उपलब्धो भविष्यति। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूषगोयलः ईवाणिज्यं भारतस्य विकासस्य मुख्यसंयन्त्रत्वेन निर्मितेश्च आवश्यकतां प्रतिपादितवान्। अद्य नवदिल्लीनगरे उद्योगमन्त्री भारतम् 2.0 इति एतत् सक्षमं कर्त्रे मुक्तजाल आंकिकीय वाणिज्यम् इत्यस्य उद्घाटनसत्रं सम्बोधितवान्। तेन कथितं यत् ईवाणिज्यक्षेत्रे बृहत् प्रौद्योगिकी समवायकारणात् समस्याः उत्पद्यन्ते तथा च देशे सर्वत्र लघु विक्रेतॄणां कृते गभीराह्वानं वर्तते। सः अवदत् यत् ईवाणिज्यं भारतस्य केवलं 4% यावत् प्रभावयति, तथापि नीतिनिर्मातृभिः एतस्मिन् विषये विचिन्त्य समाधानम् अन्विष्टव्यम्। कर्णाटक विधानसभा निर्वाचनार्थं प्रचारः तीव्रताम् उपैति। केन्द्रीय राज्यमन्त्रिणः राजनैतिक प्रमुखाः च राज्यस्य यात्रावधौ मतदातॄन् आकर्षयितुं सभाः मार्ग प्रदर्शनानि च कुर्वन्ति। कर्णाटक राज्ये मतदानं मई मासस्य दशमे दिनांके भविष्यति। भाजपा वरिष्ठनेता केन्द्रीय गृहमन्त्री अमितशाह दलस्य प्रत्याशिने सिद्धू सावादी इत्यस्मै प्रचारार्थं बगलकोट जनपदस्य तेराडाले सभां सम्बोधितवान्। राज्यस्य मुख्यमन्त्री बसवराज बोम्माई हुब्बली धारावाड पश्चिम क्षेत्रे मार्ग प्रदर्शनं कृत्वा राज्ये स्थिर सर्वकाराय भाजपां मतदानं कर्तुं जनान् प्रार्थितवान्। मंगलूरुनगरे प्रचारं कुर्वता कांग्रेसस्य अध्यक्षः मल्लिकार्जुन खड़गे इत्यनेन उक्तं यत् निर्वाचित विधायकानां मतानां आधारेण दलं स्वस्य मुख्यमन्त्रीपदस्य प्रत्याशिनः चयनं करिष्यति। लोकतन्त्रस्य भारतीय संविधानस्य च रक्षणार्थं कांग्रेस प्रत्याशिनां कृते मतदातारः मतदानं कुर्युः इति सः निवेदितवान्। कांग्रेसस्य महासचिवः प्रियंका गांधी मैसूरु चमराजनगर जनपदेषु दलस्य प्रत्याशिनां कृते प्रचारं कुर्वती अस्ति। अद्य विश्व मलेरिया दिवसः आचर्यते। मलेरिया नियन्त्रणार्थं वैश्विक प्रयत्नान् अभिज्ञानार्थं प्रतिवर्षं एप्रिल मासस्य 25 दिनांके एषः अन्ताराष्ट्रियोत्सवः आचर्यते। एषः दिवसः मलेरिया निवारणाय नियन्त्रणाय च सततं निवेशस्य सतत राजनैतिक प्रतिबद्धतायाः च आवश्यकतां प्रकाशयितुं अवसररूपेण वर्तते। राष्ट्रिय अन्वेषण संस्था इत्यनया बिहारस्य 12 संस्थानेषु प्रतिबन्धितस्य पीएफआई इत्यस्य कार्यकर्तृन् विरुध्य अन्वेषणं क्रियते। गतवर्षस्य सेप्टेम्बर मासे केन्द्रीय गृहमन्त्रालयेन पीएफआई संघटनम् अनेन च सम्बद्धाः सर्वाः संस्थाः अवैधाः घोषिताः आसन्। इण्डियन प्रीमियर लीग 20-20 स्पर्धायाम् अद्य सायंकाले 7:30 अहमदाबादस्य नरेन्द्रमोदी क्रीडांगणे गुजरात टाइटन्स दलं मुम्बई इण्डियन्स दलेन समं क्रीडयिष्यति। गतरात्रौ दिल्ली कैपिटल्स इति दलेन हैदराबाद दलं 7 धावनांकैः पराजितम् आसीत् इति वार्ताः।